अस्य श्रीकृष्णस्तोत्रमन्त्रस्य निर्दिष्टऋषि अनुष्टुप् छन्दः श्रीकृष्ण परमात्मा देवता। श्रीकृष्ण प्रीत्यर्थे सर्वाभीष्टसिद्ध्यर्थे भक्तिज्ञानवैराग्यप्राप्त्यर्थे सर्वपापक्षयपूर्वकम् मोक्षप्राप्त्यर्थे पाथे विनियोगः। तं वह्म परमं धाम निरीहो निरहङ्कृतिः निर्गुणश्च निराकारः साकारः सगुणस्वयं साक्षिरूपश्च निर्लिप्तः परमात्मा निराकृतिः प्रकृतिः पुरुषस्तं च कारणं च तयोः परम् सृष्टिस्थित्यन्तविषये च देवास्त्रयः श्रुताः ते पदंशा सर्वबीजा ब्रह्म विष्णु महेश्वराः यस्य लोम्नां च विवरे चाखिलं विश्वमीश्वर महावीरान् महाविष्णु तं तस्य जनको विभो तेजस्त्वं चापि तेजस्वी ज्ञानं ज्ञानी च तत्परः वेदे निर्वचनीयस्त्वं कस्त्वां स्तोतुमिहेश्वरः महदादे सृष्टिसूत्रं पञ्चतन्मात्रमेव च बीजं त्वं सर्वशक्तीनां सर्वशक्तिस्वरूपकः सर्वशक्तेश्वरः सर्वशक्त्याश्रयः सदा त्वमनीः स्वयं ज्योतिः सर्वानन्दसनातनः अहो आकारहीनस्त्वं सर्वविग्रहवानपि सर्वेन्द्रियाणां विषयं जानासि निन्द्रियभवा सरस्वती जडीभूता यत्स्तोत्रे यन्निरूपणे जडीभूतो महेशश्च शेषो धर्मो विधिः स्वयं पार्वती कमला राधा सावित्री वेदसूरपी वेदश्च जडतां याति को वा शक्ता विपश्चितः वयं किं स्तवनं कुर्मस्त्रियः प्राणेश्वरेश्वर प्रसन्नो भवनो देवदीनबन्धो कृपां कुरु विप्रपत्नी कृतं स्तोत्रं पूजाकाले च यः पठे सगतिं विप्रपत्नीना लभते नात्र संशयः अतश्रये कृष्णस्तोत्रसम्पूर्णम् इति श्री कृष्णस्तोत्रसम्पूर्णम् इति श्री कृष्णस्तोत्रसम्पूर्णम् कृष्णस्तोत्रसम्पूर्णम् इति श्री कृष्णस्तोत्रसम्पूर्णम् इति श्री
सम्पूर्णम्